ऋणमोचन अंगारकस्तोत्रम्। स्कन्ध उवाच ऋणग्रस्ता नराणां तु ऋणमुक्तिः कथं भवेत्। ब्रह्म उवाच वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। अस्य श्री अंगारकस्तोत्रमहामन्त्रस्य गौतमा ऋषिः अनुष्टुप् अंगारको देवता मम ऋणविमोचनार्थे जपे विनियोगः। ध्यानं रक्तमाल्यांबरधरः शूलशक्तिगदाधरः चतुर्भुजो मेषगतो वरदच्च धरासुतः। अधस्तोत्रं मंगलो भूमिपुत्रच्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मावबोधकः। लोहितो लोहितांगच्च सामगायी कृपाकरः धर्मराजः कुजो भौमो भूमिजो भूमिनन्दनः। अंगारको यमच्चैव सर्वरोगापहारकः सृष्टिकर्तापहर्ता च सर्वकामफलप्रदः। भूतिदो ग्रहपूजच्च वक्त्रो रक्तवपुः प्रभुः। एतानि कुजनामानि यो नित्यं प्रयतः पठेत् ऋणं न जायते तस्य धनं प्राप्नोच्च संशयम्। रक्तपुष्पैश्च गन्धैश्च दीपधूपादिभिस्तदा मङ्गलं पूजयित्वा तु मङ्गले हनि सर्वदा। ऋणरेखाः प्रवर्तव्यः दग्धाङ्गारैस्तदग्रतः। सप्तविंशति नामानि पठित्वा तु तदन्तिके तच्च परमार्जयेत् पश्चाद्वामपादेन सशृंसन्। एवं कृत्वा न सन्देहो ऋणहीनो धनी भवेत्। भूमिजस्य प्रसादेन ग्रहपीडा विनश्यति। येनार्जिता जगत्कीर्तिर्भूमिपुत्रेण शाश्वती। शत्रवच्च हता येन भौमेन महितात्मना। तत्प्रियतां तु भौमेद्य तुष्टो भूयात् सदा मम। मूलमन्त्रः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते महाशेष ऋणमासु विमोचय। आर्घ्यं भूमिपुत्र महातेजः सेदोद्भवपिनाकिनः। ऋणार्तस्त्वां प्रसन्नोऽस्मि गृह्णार्घ्यं नमोऽस्तु ते। इति ऋणविमोचन अंगारकस्तोत्रम्।